एवं सततयुक्ताय घोषस्वरूपास्ते ये चाप्योऽक्षरं व्यक्तं तेषां प्रियो भविष्यति श्रीभगवान् उवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परोपेतास्तन्नित्यतमामता एतवाक्षरं मणिदेशमव्यक्तपरुपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं च सन्नियमेन्द्रियग्रामं सर्वत्र समभूते ये प्राप्नुवन्ति मामेव सर्वभूतहिते रताः ये ज्योतिकतरते च अव्यक्ता शोकातचेतसा अव्यक्तायद्गति दुःखं देहेव गोत्रिवाक्यस्य एतु सर्वाणि कर्माणि मय्येषु मोक्षमत्र अनन्यनिवयोगेन मद्यन्ता उपासते तेषामहं समुद्रत्र विष्णुसंसारसागरा भवामि न चित्तपाठः मया वेच्चितचेतसा मय्येव आदर्शो मय्ये बुद्धिनिवसति निवसति मय्येव अतो ऊर्ध्वनसंशयः अथं चित्तं समाधातुं न शक्नोषि मयि स्थिरः अभ्यासयोगेन ततो मां चाप्नुधनन्दय अभ्यासेभ्यसमर्थोऽसि मत्परमो भव तदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथेतदप्यशक्तोऽसि कर्तुमर्थोऽगमाश्रितः सर्वकर्मफलत्यागं ततो कुरु यथात्मवान् श्रेयो हि ज्ञानं वासा ज्ञानं ज्ञानं विशिष्यते ज्ञानात् कर्मफलत्यागं त्यागं चातिरन्तर अद्रष्ट सर्वभूतानामेककरुणैव च निर्ममो निरहङ्कार समदुःखसुखशमी सन्तुष्टो सततयोगी यतात्मा दृढनिश्चय मय्यर्पितमनो बुद्धिः यो मद्भक्तः समे प्रियः यस्मान्नोद्विजते लोको लोकानोद्विजते क्षयः असामर्षापयोद्वेगे मुक्तो यो मुक्ताय क्षमो प्रियः क्षमो जय श्री कृष्ण।